सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राजा सुकृतशर्मा महतः राज्यस्य अधिपतिः। तदीयं राज्यं सुविशालं सम्पद्भरितं च। अतः तस्य देशस्य कोशः सर्वदा धनेन पूर्णः भवति स्म। अथ एकदा राजा अचिन्तयत्, मम नाम जनानां जिह्वासु यथा नृत्येत् तथा भव्यः कश्चन प्रासादः निर्मातव्यः इति। योग्ये मुहूर्ते प्रासादनिर्माणकार्यम् आरब्धम्। धनस्य अभावः तु न आसीत् ननु, अतः भव्यः प्रासादः अचिरात् एव निर्मितः जातः। सुवर्णरजतमौक्तिकादिभिः सह प्रासादः विशेषतः अलङ्कृतः। तस्य प्रासादस्य दर्शनाय जनाः निरन्तरम् आगच्छन्ति स्म। दीपालङ्कारादिभिः शोभमानं प्रासादं दृष्ट्वा जनाः राजानं प्रशंसन्ति स्म। एतस्मात् राज्ञः महान् सन्तोषः भवति स्म। अथ एकदा कश्चन सन्न्यासी आगतवान् राज्ञे आशीर्वाददानाय। तदा राजा आत्मना निर्मितं प्रासादं तस्मै दर्शितवान्। प्रासादस्य भव्यतां प्रशंसन् सन्न्यासी अवदत्, प्रासादस्य महती भव्यता तु श्लाघार्हा एव। एतादृशः प्रासादः जगति अन्यः न स्यात् इति। एतस्य श्रवणात् राज्ञः अन्तरङ्गं नितरां सन्तुष्टम्। तस्य मुखे सन्तृप्तिभावः व्यलसत्। क्षणं विरम्य सन्न्यासी पुनः अवदत्, राजन्, किन्तु अत्र दोषद्वयं दृश्यते इति। एतस्य श्रवणात् राजा दिग्भ्रान्तः। सः भीत्या अपृच्छत्, महात्मन्, महत्या जागरूकतया अयं प्रासादः निर्मितः, तथापि अत्र दोषद्वयं दृश्यते इति तु आश्चर्याय। उच्यताम्, अत्र दृश्यमानं दोषद्वयं किम् इति। नितरां भव्यः अपि अयं प्रासादः कदाचित् वा नाशं प्राप्स्यति एव इति तु प्रथमः दोषः। एतस्य निर्माता अपि कालान्तरे मृत्युम् आलिङ्गयिष्यति इति तु द्वितीयः दोषः इति गाम्भीर्येण अवदत् सन्न्यासी। सन्न्यासिनः कथनस्य आशयः अवगतः राज्ञा। सः किञ्चित्कालं चिन्तनमग्नः अभवत्। ततः सः सन्न्यासिनं नमस्कृत्य, महात्मन्, मम कार्यस्य अशाश्वतता अवगता मया। इतः परं मया किं करणीयम् इति उपदिश्यतां कृपया इति प्रार्थितवान्। तदा सन्न्यासी अवदत्, पुण्यजनकानां कार्याणां फलस्य नाशः कदापि न भविष्यति। अतः प्रजाहितपराणि कार्याणि अधिकाधिकतया क्रियन्ताम्। ततः प्राप्यमाणा कीर्तिः शाश्वततया स्थास्यति इति। एतदनुगुणं राजा तस्मादेव दिनात् प्रजाहितकार्येषु आत्मानं पूर्णतः नियुक्तवान्।